ह्रीं श्रीं क्लीं ऐं मनं वं मं हं सं तं पं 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 मं मं हं हं सं सं तं तं पं पं छं छं झिं झिं श्रीं श्रीं त्रं द्रां द्रीं द्रीं द्रावे द्रावे नमो ते भगवते श्रीमते ॐ ह्रीं क्रों मं पापं खण्डे खण्डे जय जय दह दह भज भज भजे भजे ॐ नमो अरं झं ज्वीं श्रीं हं सं झं वं रहय स क्षां क्षीं शुं शं शं शों शों शं च श्रीं ह्रां ह्रीं ह्रूं ह्रैं ह्रैं ह्रूं ह्रौं ह्रं ह्र त्रां त्रीं द्रावै द्रावै नमो ते भगवते श्रीमते ठ ठ अस्माकं श्रीरस्तु वृद्धिरस्तु तुष्टिरस्तु पुष्टिरस्तु शान्तिरस्तु कान्तिरस्तु कल्याणमस्तु स्वाहा। एवमस्माकं कार्यसिद्ध्यर्थं सर्वविघ्ननिवारणार्थं श्रीमद्भगवतरथ सर्वज्ञ परमेष्टि परम पवित्राय नमो नमः। अस्माकं श्री शान्ति भट्टारक पाद पद्म प्रसाद सदं शुभ्रायुरारोग्यैश्वर्याभिवृद्धिरस्तु सद्धर्म सर्षेषे परशेषे वर्गाभिसन्तु नः। ॐ प्रसादेश भगवान् पर्यन्त चतुर्विंशति अर्हन्तो भगवन्तः सर्वज्ञः परमङ्गलं देह अस्माकम् इहामुत्र च सिद्धिं ददन्तु सत्यं कार्येषु इहामुत्र च सिद्धिं प्रच्छन्तु नः। ॐ नमो ते भगवते श्रीमते श्रीमत्पार्श्वतीर्थङ्कराय श्रीमन्नत्रयरूपाय दिव्यतेजोमूर्ते प्रभामण्डलमण्डिताय द्वादशकण्ठसहिताय नञ्चतुष्टयसहिताय समक्षण केवलज्ञानलक्ष्मीशोभिताय अष्टादशदोषैः सचत्वारिसंयुक्ताय परमेष्टि पवित्राय सम्यक् स्वयंभुवे सिद्धावताय परमात्मने परमसुखाय त्रैलोक्यमहिताय अनंत संसार चक्रपरिमर्दनाय अनंत ज्ञान दर्शन वीर सुखासत्पदाय त्रैलोक्यविशंकराय सत्यज्ञानाय सत्यब्रह्मणे बृहत्कणामण्डलमण्डिताय विषयाविका श्रावकशाविका प्रमुख संगोपसर्गनाशनाय ज्ञातिकरं शङ्कराय अजराय अभवाय अस्माकं श्री श्रीमान पारस जैन जी सुरपुरा निवासिना सपरिवार एवं श्री श्रीमान संतोष जैन जी भोपाल निवासिना के शीघ्र स्वास्थ्य लाभ हेतु एवं श्रेष्ठ श्रीमान गौरव जैन जी रजनी मेरू जैन जी सुनपुरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान अक्षय जैन जी रविकांत जी संकल्प जी मयंक जी सुनीता जी सविता जी मंजू जी एवं अभय दानंद संयुक्त परिवार से एवं श्रेष्ठ श्रीमान अशोक कुमार जैन जी एडवोकेट श्रीमती मीना जी आगरा निवासिना सपरिवार एवं श्रेष्ठ श्रीमान प्रफुल्ल कुमार जैन जी श्रीमती उषा जैन जी राजन जी इंदौर निवासिना सपरिवार एवं श्रेष्ठ श्रीमती मालती देवी जी मंडावा निवासिना के शीघ्र स्वास्थ्य लाभ हेतु एवं अभय दानंद संयुक्त परिवार से एवं ज्ञानदानंद गुरुकुल के समस्त छात्र छात्राएं व्याधिं घिनन्तु व्याधिं घिनन्तु व्याधिं घिनन्तु। श्री जिनाभिषेक पूजन प्रसादम अस्माकं सेवकानां सर्वदोषोपशोपविनाशनं भवतु। ॐ नमो हृदय भगवते प्रश्नाशीष दिव्यतेजमूर्तये नमः। श्री शांतिनाथाय शांतिकराय सर्वविघ्नप्रनाशनाय सर्वरोगप्रतिविनाशनाय सर्वप्रकचितोपद्रवनाशनाय सर्वादिशान्तिकराय ॐ राम ह्रीं ह्रूं ह्रौं नमः शिवाय मम सर्वविघ्नं शान्तिं कुरु कुरु मम सर्वतुष्टिं कुरु कुरु मम सर्वपुष्टिं कुरु कुरु स्वाहा। मम कामं पतिकामं बलिकामं क्रोधं पापं वैरं च अग्निवायुभयं सर्वशत्रुविघ्नं सर्वोपसर्गं सर्वविघ्नं सर्वराज्यभयं सर्वजवदुष्भयं सर्वसर्वशिष्यादिभयं सर्वग्रहभयं।